धत्ते पुरीशं तेन वर्धस्व चाचप्यायस्व वर्धिषीमहि च वयमाचप्याशिषीमहि अचिक्रदभृशा हरिर्महामित्रो न दर्शतः सद्गुणसूर्येण विद्युतदुदविर्निधिः सुमित्रेयान आप ओषधयः सन्तु दुर्मित्रेयास्तस्मै सन्तु यो अस्मान् वेष्ययन् च वयम् विस्मः उद्भयन्तमदत्परिष्वः पश्यन्त उत्तरम् देयम् एव सूर्यमगन्मज्योतिरुत्तमम् एदो अस्येभिषेमहि समिदजित्तेजो अजित्तेजो मयि देहि यशो मे गतं देशो दान प्रतापा जगद्वस्तु सर्वं करे सत्प्रसादा मनश्चेन लग्नं गुरुरं नृपद्मे ततः किम्